ॐ श्री गणेशाय नमः। अथ श्री सूर्यदिव्यकवचस्तोत्र विनियोगः। ॐ अस्य श्री सूर्यनारायण दिव्यकवचस्तोत्र महामन्त्रस्य हिरण्यगर्भऋषिः, अनुष्टुप् छन्दः, श्री सूर्यनारायणो देवता, सोम बीजं, ह्रियां शक्तिः, यां कीलकं, श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यान। त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः, कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्, नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः, मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः, पातु मे हृदयं पूषा वक्षः पातु तमोहरः, कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः, द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः, पातु मे जानुनी सूर्यो ऊरू पातुरुविक्रमः, चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः, जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः, सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धे गुणप्रदः, सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः, अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः, सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः, तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्, शयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः, सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्, पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। श्री महामृत्युञ्जय कवच। श्री भैरव उवाच। शृणुष्व परमेशानि कवचं मनमुखोदितं, महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं, त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने, तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः, गायत्री छन्दः, श्री महामृत्युञ्जयो महारुद्रो देवता, ॐ बीजं, जूं शक्तिः, सह कीलकं, हमिति तत्त्वं, चतुर्वर्ग साधने मृत्युञ्जय कवच पाठे विनियोगः। ॐ चन्द्रमण्डल मध्यस्थं रुद्रं भाले विचिन्त्यतम्, तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं शः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे, ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दी मेऽवताच्छुती, त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः, हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु, स्कन्धौ स्कन्दपिता पातु, हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्, स्तनौ तारापतिः पातु, वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः, पार्श्वौ मे मारशासनः, शरवः पातु तथा नाभिं। शूले पृष्ठं ममावतु। शिस्रं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायाद् ऊरू मेन्दकघातकः। जागरूको वताज्जानु जङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्त मघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकर्णो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्ममः। ऐशान्यामीश्वरः पायात् आग्नेय्याम् अग्निलोचनः। नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जुं सः हं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं त्वार्चयेत् ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मी मारोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीपितृस्तोत्रम्। जाबालिरुवाच। गुरून् वद महाभाग वेदव्यास जगद्गुरो। गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चनुतप्ययः। अनुपातः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धशुत्तप्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत्। सतत पुण्यफलं कोटिं गुणमाप्नोत्य संशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतम्। ब्रह्मोवाच। ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रेताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च। नमः सदाशुतोषाय शिवरूपाय ते नमः। सदापराधक्षमिणे सुखाय सुखदाय च। दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नान तपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवानात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च। स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायेव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्ष्यौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्ष्यः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरो पातुरुविक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धे गुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। शयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। श्री महामृत्युञ्जय कवचम्। श्री भैरव उवाच। शृणुष्व परमेशानि कवचं मनमुखोदितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता। ॐ बीजं जूं शक्तिः सह कीलकं हौमिति तत्त्वं। चतुर्वर्ग साधने मृत्युञ्जय कवच पाठे विनियोगः। ॐ चन्द्रमण्डल मध्यस्थं रुद्रं भाले विचिन्त्यतम्। तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं शः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दी मेऽवताच्छुति। त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुक भैरवः कंधरां कालमथनो गलम गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथ पायादङ्गुलि संयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः शरवः पातु तथा नाभिं शूले पृष्ठं ममावतु शिस्रं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायाद् ऊरू मेन्दकघातकः जागरूकोऽवता जानु जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्त मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकर्णो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्ममः ऐशान्यामीश्वरः पायात् आग्नेय्याम् अग्निलोचनः नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं शः हं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं त्वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मी मारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीपितृस्तोत्रम्। जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चनुतप्ययः अनुपातः पितुस्तीव्रं विषं दहति यं सुतं जपादि विफलं तत्र दग्धशत्तप्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् सतत पुण्यफलं कोटिं गुणमाप्नोत्य संशयम्। शृणु वक्ष्ये पितुः स्तोत्रं। विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रेताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः। सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नान तपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवानात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायेव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्ष्यः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पातुरुविक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धे गुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् शयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। श्रीमहामृत्युञ्जय कवचम्। श्रीभैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता। ॐ बीजं जूं शक्तिः सह कीलकं होमिति तत्त्वं चतुर्वर्ग साधने मृत्युञ्जय कवच पाठे विनियोगः। ॐ चन्द्रमण्डल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं शः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दी मेऽवताच्युते। त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शरवः पातु तथा नाभिं शूले पृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायाद् ऊरू मेऽन्धकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकर्णो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्ममः। ऐशान्यामीश्वरः पायात् आग्नेय्याम् अग्निलोचनः। नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दश दिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जुं शः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं त्वार्चयेत् ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीपितृस्तोत्रम्। जाबालिरुवाच। गुरून् वद महाभाग वेदव्यास जगद्गुरो। गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चनुतप्ययः। अनुपातः पितुस्तीव्रं विषं दहति यमसुतं। जपादि विफलम तत्र दग्धशतुप्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् सतत पुण्यफलं कोटिं गुणमाप्नोत्य संशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रेताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः। सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नान तपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवानात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्म दिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायेव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्ष्यः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरो पातुरुविक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धे गुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् शयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। श्री महामृत्युञ्जय कवचम्। श्री भैरव उवाच। शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्री महामृत्युञ्जय कवचस्य। श्रीभैरव ऋषिः गायत्री छन्दः श्रीमहामृत्युञ्जयो महारुद्रो देवता। ॐ बीजं जूं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ॐ चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतां तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं शः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दी मेऽवताच्छुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथ पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शरवः पातु तथा नाभिं शूले पृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायाद् ऊरू मेऽन्तकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकर्णो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्ममः। ऐशान्यामीश्वरः पायात् आग्नेय्याम् अग्निलोचनः। नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दश दिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जुं शः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मी मारोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीपितृस्तोत्रम्। जाबालिरुवाच। गुरून् वद महाभाग वेदव्यास जगद्गुरो। गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः। पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रिया विधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चनुतप्ययः। अनुपातः पितुस्तीव्रं विषं दहति यं सुतं। जपादि विफलं तत्र दग्धशत्तप्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत्। सतत पुण्यफलं कोटिं गुणमाप्नोत्य संशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च। सुखदाय प्रसन्नाय सुप्रेताय महात्मने। सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने। सर्वतीर्थावलोकाय करुणासागराय च। नमः सदाशुतोषाय शिवरूपाय ते नमः। सदापराधक्षमिणे सुखाय सुखदाय च। दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नान तपो होम जपादि यस्य दर्शनं। महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवानात् कोटिशः पितृतर्पणम्। अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च। स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः। स ध्रुवं प्रविधायेव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं। हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्ष्यः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पातुरुविक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धे गुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। शयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। श्री महामृत्युञ्जय कवच। श्री भैरव उवाच। शृणुष्व परमेशानि कवचं मनमुखोदितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतम्। यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमम् त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता। ॐ बीजं जूं शक्तिः सह कीलकं हमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ॐ चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं शः हौं शिरः पातु देवो मृत्युंजयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दिमेवताच्युति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शरवः पातु तथा नाभिं शूले पृष्ठं ममावतु। शिस्रं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायाद् ऊरू मेन्दकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फो पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकर्णो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्ममः। ऐशान्यामीश्वरः पायात् आग्नेय्याम् अग्निलोचनः। नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जुं शः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं त्वार्चयेत् ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मी मारोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीपितृस्तोत्रम्। जाबालिरुवाच। गुरून् वद महाभाग वेदव्यास जगद्गुरो। गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चनुतप्ययः। अनुपातः पितुस्तीव्रं विषं दहति यं सुतं। जपादि विफलं तत्र दग्धशत्तप्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत्। सतत पुण्यफलं कोटिं गुणमाप्नोत्य संशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रेताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः। सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नान तपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवानात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायेव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति।